यच्छन्ति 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 यन्नादः नाद एवैवान्नादो नाद एवान्नादैत्यन्नादः एव भवति भवत्येवैव
भवति भवति बहुरूपः रूपं बहुरूपम्
Tama
ఆత్మానం బృహస్పతి బృహస్పతి స్పందం బృహస్పతి ్రహ్మవత్ సమవా
रुन्धे रुन्धे वावरुन्धे नारणे मै नारणे गोरुन्धे रुन्धे मै त्रावरणे त्रावरणे द्रुपान्द्रुपां मै त्रावरणे मै त्रावरणे द्रुपां त्रावरणे विदमै त्रावरणे द्रुपामास्त्रुपान्द्रुपामा रोगामिदते रोगां भेदन भेदार भेदार वृष्टिकामो वृष्टिकामो भेद भेद वृष्टिकामः मैत्रं मैत्रं वृष्टिकाम वृष्टिकाम मैत्रं मैत्रं वै वै मैत्रं मैत्रं वै वारुणे वारुण्य हर हर वारुणे रात्रि वारुणे रात्राभ्यामहोरात्राभ्यामो रात्रि रात्राभ्यात्राभ्यां खलु रात्राभ्यामित्यः रात्राभ्यां ఏష ఏష రస